शैलाधिप एव दैवतन्नः वृषभाद्रेश्वर एव दैवतन्नः मणिशैलाधिप एव दैवतन्नः भगवान् वेङ्कट एव दैवतन्नः श्री श्रीनिवास परदैवतन्नः श्री श्रीनिवास परमन्ददन्नः श्री श्रीनिवास कुलदैवतन्नः श्री श्रीनिवास परमागतिर्नः वक्त्राब्जे भाग्यलक्ष्मी करतलकमले सर्वदा धनलक्ष्मी दोर्जन्ये वीरलक्ष्मी हृदयदर्शिते भूतकारुण्यलक्ष्मी खड्गाग्रे शौर्यलक्ष्मी निखिलगुणगणाडम्बरे कीर्तिलक्ष्मी सर्वाङ्गे सौम्यलक्ष्मी त्वयतु विजयनां सर्वसाम्राज्यलक्ष्मी श्रीर्वच्चस्वमायुष्यमारोग्यमाविधात्योभामानं महीयते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति प्रसन्न वेङ्कटेश्वर प्रसाद सिद्धिरस्तु तथास्तु समस्त राज्याधिकार योग्यता सिद्धिरस्तु तथास्तु सत्यासः सन्तु यजमानस्य कामाः